अथ अन्तरात्मस्थलम् यदा निरस्तं जीवत्वं यदा निरस्थं जीवत्वम् भवेद्गुर्वनुबोधतः भवेद्गुर्व अनुबोधतः तदान्तरात्मभावोऽपि तदान्तरात्मभावोऽपि निरस्तस्य भवे ध्रुवम् निरस्तस्य भवेत् ध्रुवम् देहस्थितोऽप्ययम् जीवा देहस्थितोऽप्ययम् जीवा देहसङ्ग विवर्जितः देहसङ्गविवर्जितः बोधात् परात्मभावित्वात् बोधात् परात्मभावित्वात् अन्तरात्मेति कीर्तितः अन्तरात्मेति कीर्तितः आत्मान्तरालवर्तित्वात् आत्मान्तरालवर्तित्वात् जीवात्म परमात्मनोः जीवात्म परमात्मनो योगादुभय योगादु अन्तरात्मेति कीर्तितः अन्तरात्मेति कीर्तितः अहङ्कारस्य सम्बन्धात् अहङ्कारस्य सम्बन्धात् मनुष्यत्वादि मनुष्यत्वादिविभ्रमः न स्वभाव इति ज्ञानात् न स्वभाव इति ज्ञानात् अन्तरात्मेति कथ्यते अन्तरात्मेति कथ्यते यथा पद्मपलाशस्य यथा पद्मपलाशस्य न सङ्गो वारिणा भवेत् न सङ्गो वारिणा भवेत् तथा देहजुशोप्यस्य तथा देहजुशोप्यस्य न शरीरेण सङ्गतिः न शरीरे ना ेन सङ्गतिः नीडस्थितो यथा पक्षी नीडस्थितो यथा पक्षी नीडाद्भिन्नः प्रदृश्यते नीडाद्भिन्नः प्रदृश्यते देहस्थितस्तथात्मायम् देहस्थितस्तथात्मायम् देहादन्यः प्रकाश्यते देहादन्यः प्रकाश्यते आच्छाद्यते यथा चन्द्रो आच्छाद्यते यथा चन्द्रो मेघैरासङ्गवर्जितैः मेघैरासङ्गवर्जितैः तथात्मा देह सङ्घातैः तथात्मा देह संघातैः असङ्गपरिवेष्टितः परिवेष्टितः असङ्ग निर्ममो निरहंकार निर्ममो निरहंकार निरस्तोपाथिविक्लवः निरस्थोपाथिविक्लवः देहस्थोऽपि सदा ह्यात्मा देहस्थोऽपि सदा ह्यात्मा शिवम् पश्यति यो गतः शिवम् पश्यति यो भोक्तृभोज्य परित्यागात् भोक्तृभोज्य परित्यागात् प्रेरकस्य प्रसादतः प्रेरकस्य प्रसादतः भोक्तृताभावगलितः भोक्तृता भावगलितः स्फुरत्यात्मा स्वभावतः स्फुरत्या त्मा स्वभावतः सर्वेषाम् प्रेरकत्वेन सर्वेषाम् प्रेरकत्वेन शम्भुरन्तः स्थितः सदा शम्भुरन्तः स्थितः सदा तत्परिज्ञानयोगेन तत् परिज्ञानयोगेन योगी नन्दति मुक्तवत् योगी नन्दति मुक्तवत् इति अन्तरात्मस्थलम्